ॐ गङ्गणपतये नमः श्रीगणेशमङ्गलाष्टकं स्तोत्र गजाननाय गाङ्गेय सहजाय सदात्मने गौरीप्रियतनुजाय गणेशायास्तु मङ्गलं नागयज्ञोपवीताय न तविघ्नविनाशिने नन्द्यादिगणनाथाय नायकायास्तु मङ्गलं हि ववक्त्राय चेन्द्रादि वन्दिताय चिदात्मने ईशानप्रेमपात्राय नायकायास्तु मङ्गलं सुमुखाय सुषुण्डाग्रो क्षिपितामृतघटाय च सुरवृन्दनिषेव्याय चेष्टदायास्तु मङ्गलं चरणावनतानर्थतारणायास्तु मङ्गलं वक्रतुण्डाय वटवे वन्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गलं प्रमोदमोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विगहर्तेस्तु मङ्गलं श्लोकाष्टकमिदं पुण्यं मङ्गलप्रदमादरात् पठितव्यं प्रयत्नेन सर्वविज्ञानिवृत्तये